எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாலோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராமை இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்க்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. अथ चतुर्थाष्टके सप्तमोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। इन्द्रं वः वो नरः नरः सख्याय सख्याय सेबुः सेबुर्महः महो यन्ताः यन्तः सुमतये सुमतये चकानाः सुमतय इति सुमतये चकाना इति चकानाः महो हि दाता दाता वज्राहस्तः वज्राहस्तो अस्ति वज्राहस्त इति वज्रहस्तः अस्ति महा महामोरन्वम् ॐ यद्यों रन्वमवासे अवासे यजध्वम् यजध्वमिति यजध्वम् आयस्मिन् यस्मिन् हस्ते हस्ते नर्याः नर्या मिमिक्षुः मिमिक्षुरारथे आरथे रथे हिरण्यये हिरण्यये रथेष्ठाः रथेस्था इति रथेस्थाः आरश्मयाः रश्मयो गभस्त्योः गभस्त्योस्थूरयोः स्थूरयोराध्वन् आध्वन् अध्वन्नश्वासः अश्वासो वृषाणः वृषाणो युजानाः युजाना इति युजानाः श्रियेते ते पादा पादा दुवाः दुव आमिमिक्षुः आमिमिक्षुः मिमिक्षुर्धृष्णुः धृष्णुर्वज्री वज्री शवासा शवासा दक्षिणावान् दक्षिणवानिति दक्षिणवान् वसा आनो अत्कम् अत्कम् सुरभिम् सुरभिम् दृशे दृशे गम् कम् स्वाहा स्वा अर्ण नृतो नृतमिशिरः नृतो इति नृतो इशिरो बभूथ बभूथेति बभूथ स सोमाः सोम आमिश्लतमः आमिश्लतमः सुतः आमिश्लतम इत्यामिश्लतमः सुतो भूत् भूद्यस्मिन् यस्मिन् पक्तिः पक्तिः पच्यते पच्यते सन्ति सन्ति धानाः धाना इति धानाः इन्द्रं नराः नरस्तुवन्ताः स्तुवन्तो ब्रह्मकाराः ब्रह्मकारा उक्था ब्रह्मकारा इति ब्रह्मकाराः उक्था शंसन्तः शंसन्तो देववाततमाः देववाततमा इति देववाततमाः न ते अन्ताः अन्तः शवासः शवासो धायि धाय्यस्य अस्य वितो तु बाबधे रोदसी रोदसी महित्वा रोदसी इति रोदसी। महित्वेति महित्वा आता ता सूरिः बृह्णति तोतुजानः तोतुजानो यूथेवाप्सु यूथेवेति यूथा इव अप्सु समीजमानः अप्सित्यप्सु समीजमान ऊती समीजमान इति समीजमानः ऊतीत्यूती एवेत् इदिन्द्राः इन्द्रः सुहवा ऋष्वः सुहवयति सुहवाः ऋष्वो अस्तु अस्तूति ऊती अनूति हिरिशिप्रः हिरिशिप्रः सत्त्वा हिरिशिप्रयति हिरिशिप्रः सत्त्वेति सत्त्वा एवा हि जातः जातो असमात्योजाः पुरो असमात्योजा इत्यसमाति ओजाः पुरु च वृत्रा हनति निदस्योन् दस्योनिदस्योन् भूय यद्वा आवृधे वीर्याय ववृध इति ववृधे वीर्यायं एको अजुर्यो दयते वसूनीति वसूनि प्ररिरिचे दिव इन्द्रः पृथिव्या अर्धमित् इदस्य अस्य प्रतिरोदासि उभे रोदासि इति रोदासि उभे इत्युभे अधा मन्ये बृहदासुर्यम् असुर्यहमस्य अस्य यानि दाधार न गिरामिहिनाति आमिहिनाति मिनातीति मिनाति दिवे दिवे सूर्याः दिवे दिव इति दिवे दिवे सूर्यो दर्शतो भूद्वि विसत्मानि सत्मान्युर्विया उर्विया सुक्रतोः सुक्रतुर्धात् सुक्रतुर्दि सुक्रतोः धादति धात् अद्याचित् छिन्दो नूचित् चित्तत् ततपाः अपो नदीनां यदा आभ्यो अराधो गातुमिन्द्र इन्द्रेति इन्द्र निपर्वाताः पर्वाता आत्मसदोनि आत्मसद इत्यत्मसदाः निषेदुः सेदुस्त्वजा दृढानि सुक्रतो रजांसि सुक्रतो इति सुक्रतो रतांसीति रतांसि सत्यमित् यत्तत् तन्न न त्वावान् अन्यः त्वावानिति त्वावान् अन्यो अस्तीन्द्र इन्द्रादेवः देवो न मर्त्याः मर्त्यो ज्यायानिति ज्यायान् अहन्नहिं वर्षयानमर्नो वा आसृजः असृजो अपः अपो अच्छ आसमुद्रम् समुद्रमिति समुद्रम् त्वमपः अपो विदुराः दुरो विशोचीः विशोचीरिन्द्र इन्द्र दृढमारुजः अरुजः पर्वतस्यैति पर्वतस्य राजा अभवो जगातश्चर्षणीनां साकं सूर्यं जनयन् यामुषासम् उषसमित्युषसम् अभूरेकाः एको रयिपते रयीणां रयिपत इति रयिपते रयीणामाहस्तायोः हस्तायोरधिताः अधिथा इन्द्रकृष्टेः कृष्टेरते कृष्टेः विलोके लोके अप्सु तनये अप्स्वित्यप्सु तनये च सूरे वोचन्त अवोचन्त चर्षणयो विवाचः विवाचयति विवाचः त्वद्भिया भियेन्द्र इन्द्रपार्थिवानि विश्वाच्युता चिच्च्यावयन्ते रजांसि च्यवयन्त इति च्यवयन्ते रजांसि रजांसि यावाक्षामा पर्वतसः। पर्वता सोपनानि मनानि विश्वं दृढं भयते अज्मन्नादे आदे प्रगितिहिते त्वं कुत्सेनाभि अभिशुष्णमिन्द्र इन्द्राशुषम् अशुषं युध्यकुजावं गविष्टौ इष्टौ दशप्रभित्वे अथ प्रभित्वयति प्रभित्वे अथ सूर्यस्य मुषायश्चक्रम् चक्रमभिवेः रपांसि त्वं शतान्यव अवशम्बारस्य पुरो जघन्था प्रतीनि दस्योरिति तस्योः अशिक्षो यत्र शच्या शतीवो दिवो ओदासाय शतीव यतिः शतीवः दिवो ओदासाय सुन्वते दिवो ओदासाय दिवाः दासाय सुन्वते सुदक्रे भरद्वाजाय सुदक्रयति सुदक्रे भरद्वाजाय गृणते भरद्वाजायेति भरद्वाजाय गृणते वसोनीति वसोनि सत्यसत्त्वन् महते सत्यसत्त्वन्निति सत्यसत्त्वन् महते रणाय रथमातिष्ठ तिष्ठ तुविनुम्न भीमम् तुविनुम्नेति तुविनृम्न भीममिति भीमम् याहि प्रपथिन्नवसा प्रपथिन्निति प्रपथिन् अवसोप उपमद्रिक् प्रच श्रुतश्रावय चर्षणिभ्यः श्रवयेति श्रवय चर्षणिभ्य इति चर्षणिभ्यः अपोर्व्यापुरुतमानि पुरुतमा अन्यस्मै पुरुतमानीति पुरुतमानि अस्मै महे वीराय तपसे तुराजेति तुराज विरप्शिने वज्रिणे विरप्शिन इति विरप्शिने वज्रिणे शन्तमानि पचांसि शन्तमानीति शान्तमानि पचांस्यासा आशास्तवीराय दक्षमिति दक्षम् स मातरा सूर्येण कवीनामवा आसयत् रुचदद्रिम् अद्रिम् गृणान इति गृणानः स्वाधेभिरिति स्वाधीभिः ऋक्वाभिर्वावशानः ऋक्वाभिरित्ऋक्वाभिः वावशान उदुसृजानाम् उसृजानामसृजत् असृजन् नितानपिति नितानम् सवह्निभिः वह्निभिर्ऋक्वाभिः वह्निभिरिति वह्निभिः ऋक्वाभिर्गोषु ऋक्वाभिरित्ऋक्वाभिः गोषु शश्वन्मिदज्ञोभिः पुरुकृत्वा मिदज्ञोभिरिति मिदज्ञोभिः पुरुकृत्वा जिगाय पुरुकृत्वेति पुरुकृत्वा जिगायेति जिगाय पुरः पुरोहा सखेभिः पुरोहेति पुरः सखेभिः सखेभिरिति सखेभिः सखीयन् दृढाः सखियन्निति सखियन् दृढारुरोच कविभिः कविभिरिति कविभिः कविः सन्निति सन् स नीव्याभिर्जरितारम् जरितारमच्छ अच्छा महः महो वाजेभिर्महद्भिः महद्भिश्च महद्भिरिति महद्भिः च शुष्मैरिति शुष्मैः पुरुवीराभिर्वृषभ पुरुवीराभिरिति पुरुवीराभिः वृषभक्षितीनाम् क्षितीनामागिर्वनः गिर्वनः सुपिताय प्रजाहि याहीति याहि ससर्गेण शवसा तक्तो अत्यैरपः अप इन्द्रो दक्षिणतस्तु तुराषालिति तुराषाट् इत्था सृजाना अनापावृतर्थम्। अनापवृदित्यनापवृत् अर्थं दिवे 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 विविशुः दिवे देव इति दिवे दिवे विविशुरप्रपृश्यम् अप्रपृश्यमित्यप्रपृश्यम् य ओजिष्ठः ओजिष्ठ इन्द्र इन्द्रतम् तं सु सुनाः नोदाः दामदाः मदो वृषन् वृषन् स्वभिष्टिः स्वभिष्टिर्दास्वान् स्वभिष्टिर्देशो अभिष्टिः दास्वानिर्दास्वान् सोऽवश्वं यो वनवहत् वनवत्स्वश्वाः स्वश्वो वृत्रा स्वश्वयुतेषु अश्वाः वृत्रा समत्सु समत्सु सासहात् समत्सुते समत्सु सासहादमित्राहन् ससहरिते ससहात् अमित्रानित्यमित्राहन् त्वां हि इन्द्र इन्द्रावासे अवासे विवाचः विवाचो हवन्ते विवाच इति विवाचः हवन्ते चर्षणजाः चर्षणयः शूरसादौ शूरसादाविति शूरसादौ त्वं विप्रेभिः विप्रेभिर्वे विपनेन पनेन्द्रशायः शायस्त्वोताः त्वोत इति त्वा ऊतः इत्सनीता सनीता वाजम् वाजमर्वा अर्वेत्यर्वा त्वं तान् तान् इन्द्र इन्द्रोभयान् उभयान् अमित्रान् अमित्रान् दासा दासा वृत्राणि वृत्राण्यार्या आर्या च शूर शूरेति शूर वधीर्वने एव सुधीतेभिः वने वेति वना इव सुधीतेभिरत्कैः सुधीतेभिरिति सुधीतेभिः अत्कैरापृत्सु आपृत्सु पृत्सुदर्शि पृत्सुते पृत्सु दर्शि नृणां नृणां नृतम नृतमेति नृतम स त्वं त्वन्नाः न इन्द्र इन्द्राकहवाभिः अकहवाभिरूति ऊती सखा सखा विश्वायोः विश्वायोरविता विश्वायुरिते विश्वा आयुः अविता वृधे वृधे भूः भूरिते भूः सर्षातायत् स्वस्साते स्वाह साता यद्भजा आमसि भजा आमसि त्वा त्वा युध्यन्तः युध्यन्तो नेमधीता नेमधीता पृत्सु नेमधितेति नेमधीता पृत्सु शूर पृत्स्विते पृत्सु शूरेति शूर नूनन्नाः न इन्द्र इन्द्रापराय अपरायः च तस्याः स्या भव भव मृळीकः मृळीक उत उतनाः नो अभिष्टौ अभिष्टावित्यभिष्टौ इत्था गृणन्ताः गृणन्तो महिनस्य महिनस्य शर्मन् शर्मन् दिवि दिविश्याम श्यामपार्ये पार्ये गोषतहमाः गोसतमा इति गोसतहमाः सञ्च च त्वे त्वे जग्मुः त्वे इति त्वे जग्मुर्गिराः गिरा इन्द्र इन्द्रपूर्वीः पूर्वीर्वि वि च त्वत् त्वद्यन्ति यन्ति विभ्वाः विभ्वो मनीषाः विभ्वा इति विभ्वाः मनीषा इति मनीषाः पुरा नूनं नूनं च स्तुतयाः स्तुतय ऋषीणां पस्पृध्रे पस्पृध्र इन्द्रे इन्द्रे अधि अध्युक्थार्का उक्थार्केत्युक्थ अर्का पुरुहूतो यः पुरुहूत इति पुरुहूतः यः पुरुगूर्तः पुरुगूर्तरुभ्वाः पुरुगूर्त इति पुरुगूर्तः रुभ्वाम् एकः एकः पुरुप्रशस्तः पुरुप्रशस्तो अस्ति पुरुप्रशस्त इति पुरुप्रशस्तः अस्ति यज्ञैः यज्ञैरिति यज्ञैः रथो न महे महे शवासे शवासे युजानः युजानो ओस्माभिः अस्माभिरिन्द्राः इन्द्रो अनुमाद्याः अनुमाद्यो भूत् अनुमाद्यजित्यानुमाद्याः भूतिति भूत् न यं यं हिंसन्ते हिंसन्ति धीतजाः धीतयो न वाणीः वाणीरिन्द्रम् इन्द्रं नक्षन्ते नक्षन्तीत्। इदभि अभिवर्धयन्तीः वर्धयन्तीरिति वर्धयन्तीः इति स्तोताराः स्तोतारः शतं यत् यत्सहस्रं सहस्रं गृह्णन्ति गिर्वहनसं शं तत् तदस्मै अस्मा इत्यस्मै अस्मा एतत् एतद्दिवि दिव्या अर्चेव मासा अर्चेवेत्यर्चा इव मासा मिमिक्ष इन्द्रे न्यायामि अयामि सोमाः सोम इति सोमाः जनन्न न धन्वन्नभि अभिसं संयत् यदापाः आपः सत्रा वा आवृतुः ववृधुर्हवानानि ववृधुरिति ववृधुः हवानानि यज्ञैरिति यज्ञैः अस्मा एतत् एतन्महि मह्या आङ्गूषमस्मै अस्मा इन्द्राय स्तोत्रं मतभिरवाचि मतभिरिति मतभिः अवाचीत्यावाचि असद्यथा यथा महते वृत्रतूर्ये इन्द्राः वृत्रतूर्य इति वृत्रतूर्ये इन्द्रो विश्वायोरभिता विश्वायुरिति विश्वा आयुः अभिता वृधश्च चेति च तदा भुवन् रथक्षयानि ब्रह्म रथक्षयानीति रथक्षयानि ब्रह्म कदा स्तोत्रे सहस्रपोष्यं दाः सहस्रपोष्या अमिति सहस्रपोष्यं दा इति दाः कदा स्तोमं वासयोऽस्य अस्य राजा कदा धियः करसि वाजरत्ना इति वाजरत्नाः कर्हि स्वित्तत् तदिन्द्र इन्द्र यत् यन्द्रभिः नृभिर्नृभिः नृन् वीरैर्वीरान् नीलया आसे जयाजीन् आजीनित्याजीन् त्रिधातुकाः त्रिधातु गा अधि जयासि गोष्विन्द्र इन्द्रद्युम्नं स्वर्वद्धेहि स्वर्वदिति स्वाहवत् देह्यस्मे अस्मे यत्यस्मे हरिः स्वित्तदिन्द्र यज्जारित्रे विश्वप्सु ब्रह्म विश्वप्सुति विश्वाप्सु ब्रह्म प्रणवः शविष्ठेति हितविष्ठा कदा धियो न नियुताः नियुतो युवासे नियुत इति नियुताः युवासे कदा गोमाघा हवनानि गोमघेति गोमाघा हवनानि गच्छाः इति गच्छाः स गोमाघा जरित्रे गोमाघा इति गोमाघाः जरित्रे अश्वश्चन्द्रा वाजश्रवसः अश्वचन्द्रा इत्यश्वचन्द्राः वाजश्रवसो अधि वाजश्रवस इति वाजश्रवसः अधि देहि वृक्ष इति वृक्षाः पीपिहीषाः इषः सुदुघामिन्द्र सुदुघामिति सुदुघाम् इन्द्रधेनुं भरद्वा आजेषु सुरुचाः भरद्वा आजेष्विति भरद्वा आजेषु सुरुचो रुरुच्याः सुरुच इति सुरुचाः रुरुच्या इति रुरुच्याः तमानूनं नूनं वृजनामन्यथा अन्यथा आचित् चिच्छूराः शूरो यत् यच्छक्रवि विदुराः दुरो गृणीषे इति गृणीषे मानिः निरहरम् अरं शुक्रदुघस्य धेनोः शुक्रदुघस्येति शुक्रदुघस्य धेनोरा आङ्गिरसान् ब्रह्मणा विप्रजिन्वा जिन्वेति जिन्वा सत्रामदासः मदासस्तव तव विश्वजन्याः सत्रा विश्वजन्यायते विश्वजन्याः सत्रा राजाः रायोध अधये ये पार्थिवासः पार्थिवास इति पार्थिवासः सत्रा वाजानामभवः अभवो विभक्ता यत् विभक्तेते विभक्ता यद्देवेषु धारयाथा असुर्यम् असुर्या अमित्यासुर्यम् अनुप्रयेजे ये जनाः जनवोजाः ओजो अस्य सत्रा दधिरे अनु वीर्याय आयेति वीर्याय स्योमगृभे दुधाये स्योमगृभयति स्योमगृभे दुधजेर्वहते अर्वहते च चक्रतुम् क्रतुम् वृञ्जन्त्यपि अपि वृत्रहत्यजते वृत्रहत्ये तं सध्रीचेः ऊतजो वृष्ण्यानि पौंस्यानि नियुतः षष्ठुः नियुतयते नियुताः षष्ठुरिन्द्रम् इन्द्रमितेन्द्रम् समुद्रन्न न सिन्धाव उक्थसुष्मावरुव्यचहसम् उक्थसुष्मा इत्युक्थसुष्माः रुव्यचासं गिराः रुव्यचासमित्योरुव्यचासं गिर आविशन्ति विशन्तीति विशन्ति स राजः खामुप सृजा गृणानः पुरुश्चन्द्रस्य त्वम् पुरुचन्द्रस्येति पुरुचन्द्रस्य त्वमिन्द्र इन्द्रवस्वाः वस्व इति वस्वाः पतिर्बभूथ सहमः असामो जनानामेकाः एको विश्वस्य भुवनस्य राजा राजेति राजा स तु श्रुधि श्रुत्यायः यो दुवोयुः दुवोयुर्द्यौः दुवोजिरिति दुवः द्यौर्न न भूमाभिराजाः राजो अर्यः अर्य इत्यर्यः असो यथा नः न शवसा चकानो युगे वजासा युगे युगे वजासा चेकीतान इति चेकीतानः अर्वाग्रथम् रथम् विश्ववारन्ते विश्ववारमिति विश्ववारम् तवुग्र उग्रेन्द्र इन्द्रायुक्तासाः युक्तासो हराजः हराजो वहन्त्विति वहन्तो कीरिश्चित् चेद्धि हित्वा हवते स्वर्वान् धीमहि स्वर्वाणिति स्वाहवान् धीमहि सधमादाः सधमानस्ते सधमानयति सधमादाः ते अद्येत्यद्य प्रोद्रोणे प्रो इति प्रो द्रोणे हराजः कर्म आग्मन् पुराणासाः पुराणासरुध्यन्तः रुध्यन्तो अभूवन्नित्यभूवन् इन्द्रो नः नो अस्य पूर्व्यः पपीयाद्युक्षः युक्षो मदस्य सोम्यस्य राजा राजेति राजा आरस्राणासश्रवसानम् आरस्राणासगित्या आरस्राणासाः श्रवसानमच्छ अच्छेन्द्रम् इन्द्रम् सुचक्रे रथ्या आसः सुचक्रजति सुचक्रे रथ्या आसो अश्वाः अश्वा इत्यश्वाः अभिश्रवाः श्रवरुध्यन्तः रुध्यन्तो वहेयुर्नो नूचित् छिन्नो वायोरमृतम् अमृतं विदस्येत् दस्येदिति दस्येत् वरिष्ठो अस्य दक्षिणामियर्तीन्द्राः। इन्द्रो मघोनां तुविकोर्मितामः तुविकोर्मितामयुते तुविकोर्मितामः यजा अह वद्रिवः पर्यासि वद्रिवयते वद्रिवः पर्यास्यंहाः पर्यासीते पर्यासि अम्भो मघा मघा च धृष्णो दयासे धृष्णो इति धृष्णो दयासे विसूरीन् सूरीनिति सूरीन् इन्द्रो वाजस्य स्थवीरस्य दाता दातेन्द्राः इन्द्रो गीर्भिर्वर्धताम् गीर्भिर्ते गेहिभिः वर्धताम् वृद्धमाः इति वृद्धमाहाः इन्द्रो वृत्रम् हरिष्ठो अस्तु सत्त्वा आता ता सूरिः प्रणते तोतुः जान इति तोतुः जानः अपादितः इत उत उतो नः ओङ्गित्यो नश्चित्रतमः चित्रतमो महीं चित्रतमयुते चित्रतमः महीं भर्षद्युमतेमिन्द्राहूतिम् जुमतेमित्युमतेम् इन्द्राहूतिमितीन्द्राहूतिम् पन्यासेम् धीतिम् दैव्यस्य यामन् जनस्य रातिम् वनते सुदानुरुते सुदानोः दूराच्चित् चिदावासतः वसतो अस्य कर्णा घोषादिन्द्रस्य तन्यते ब्रुवाण इति ब्रुवाणः इयमेनम् एनं देवहोतिर्ववृत्यात् देवहोतिरिति देवाहूतिः वृत्यान्मद्र्यग् मद्र्या अगिन्द्रम् इयमृच्छमाना तं वाह वो धिया परमया पुराजामजरम् पुराजामिति पुराजाम् अजरमिन्द्रम् इन्द्रमभि अभ्यानोषि अनोष्यर्कैः अर्कैरित्यर्कैः ब्रह्मा च गिराः गिरो लधिरे समस्मिन् अस्मिन् महांश्च स्तोमाः स्तोमो अधि वर्धदिन्द्रे इन्द्र इतीन्द्रे वर्धाद्यम् यज्ञः यज्ञवुत उत सोमाः सोम इन्द्रम् वर्धाद् ब्रह्म गिराः गिरावुक्था च मन्मेति मन्म वर्धाः अहैनम् येनमुषसाः उषसो यामन्नक्तोः अक्तोर्वर्धान् वर्धान्मासाः मासाः शरदो द्यावाः द्याव इन्द्रमितेन्द्रम् एवाजज्ञानम् सहसे असामि वावृधानम् राधासे ववृधानमिति ववृधानम् राधासे च श्रुतायेति श्रुताय महामुग्रम् उग्रमवासे अवासे विप्र नूनमाविवासेम विवासेम वृत्रदूर्येषु वृत्रदूर्येष्वते वृत्रदूर्येषु मन्द्रस्य कवेर्दिव्यस्य वह्नेर्विप्रमन्मनः विप्रमन्मनो वचनस्य विप्रमन्मनजति विप्रमन्मनः वचनस्य मध्वाः इति मध्वाः अपानः नस्तस्य सदनस्य देवेशाः इशो युवस्व गृणते गो अग्राः इति गो अग्राः अजमूषानः उषानः पर्यद्रिम् अद्रिमुस्राः उस्रा ऋतधेतिभिः ऋतधेतिभिर्ऋतयुग् ऋतधेतिभिर्ऋतधेतिभिः ऋतयुग्यो जानः। ऋतयुगित्रेतयुग् युजानजति युजानः वृजदरुग्नम् अरुग्नम् विबलस्य बलस्य सानुम् पनीङ्ग्रवचोभिः वचोभिरिति वचःभिः अभियोधत् योधदिन्द्राः इन्द्र इतीन्द्राः अयम् योदयदद्युतः अद्युतो व्या अक्तून् दोषा वस्तोः शरद इन्दुरिन्द्र इन्द्रेति इन्द्र इमम् केतुमहदधुः अदधुर्नो नोचित् चिदह्नाम् शुचिः जन्मन उषसाः शुचिः जन्मन यदि शुचिः जन्मनः उषतश्चकार चकारेतिः चकार अयम् रोचयदरुचाः अरुचो रुचानः रुचानो अयम् वासयद्वि ऋतेन पूर्वीर्ते पूर्वीः अयमीयते ईयत ऋतजग्भिः ऋतजग्भिरश्वैः ऋतजग्भिरित्यृतजग्भिः अश्वैः स्वर्विदा नाभीना स्वर्विदेति स्वः विदा नाभीना चर्षणिप्रायते चर्षणिप्राः नो गृणानः गृणानो गृणते प्रत्नराजन् राजन्निशाः इषः पिन्व वसुतेजाय पूर्वीः वसुतेजायेति वसुतेजाय पूर्वीर्ते पूर्वीः अप ओषधीरविषा वनानि गाः गा अर्वतो नृचसे रिरीहि इन्द्र पिब तुभ्यम् सुतो मदायाव अपस्य हरि हरि इति हरि विमुच सखाय उत प्रगाय गाय गण आनिषद्य निषद्याथ निषद्येति निषद्य अथा यज्ञाय गृणते वयाः वयोधाः धा इति धाः अस्य पिब यस्य यज्ञान इन्द्रमदाय क्रत्वे अपिबो विरप्शिन्निति विरप्शिन् तमोते ॐ युद्यो ते गावो नर आपाः आपो अद्रीः अद्रिन्दुम् इन्दुम् समह्यन् पीतये समस्मै अस्मा इत्यस्मै समिद्धे अग्नौ समिद्धैः समिद्धे अग्नौ सुते सुरजेन्द्र इन्द्र सोम आत्वा त्वा वहन्तु हराजो बहिष्ठा इति बहिष्ठाः त्वायता मनसा त्वायते त्वायता मनसा जोहवीमीन्द्र इन्द्राय आयाहि याहि सुविताय महे नाः नजति नः आया आहि याहि शश्वादुशता उशता यजाथेन्द्र इन्द्र महामनसा सोमपेयमिति सोमपेयम् उपब्रह्माणि शृणव इमानाः अथ ते यज्ञस्तन्वे एव याः वयोधात् धादति धात् यदिन्द्र दिवि पार्ये यद्रधाक् यद्वा वा स्वे सदाने यत्र वा वासि असीत्यसि अतो नः नो यज्ञमवासे नियुत्वान् सदोषाः पाहि। सजोषायति स जोषाः पाहि गिर्वणः गिर्वणो मरुद्भिः मरुद्भिरिति मरुद्भिः अहेतमान उपयाहि याहि यज्ञं तुभ्यं पवन्त इन्दावः सुतास इति सुतासाः गावो न वज्रिन् स्वमोगाः ओको अच्छेन्द्र इन्द्रागाहि आगाहि गहि प्रथमो यज्ञियानामिति यज्ञियानां या ते काकुत् सुकृता सुकृते सुकृता या वरिष्ठा यजा शश्वत् पिबासि मध्वा ऊर्मिमित्यूर्मिं तया पाहि प्रते ते अध्वर्युरस्थात् सन्ते ते वज्रो वर्ततामिन्द्र गव्युरिति गव्युः एष द्रप्सो वृषभो विश्वरूप इन्द्राय विश्वरूप इति विश्वरूपः इन्द्राय वृष्णे समकारि अकारि सोम इति सोमाः एतं पिब हरिवः हरिवयति हरिवः स्थातरुग्र उग्रयस्य यस्येषीषे ईशीषे प्रतिवियः प्रतिवीति प्रतिवि यस्ते ते अन्नमित्यन्नं सुतः सोमाः सोमो असूतादिन्द्र इन्द्रवस्यानयम् अयं श्रेयान् चिकितुषे रणायेतिरणाय एतं तितिर्वः उपयाहि याहि यज्ञं तेन विश्वास्तवीषीः आपृह्णस्व वृणस्वेति वृणस्व वयामसि त्वा त्वेन्द्र इन्द्र याह्यर्वाङ् अरं ते सोमाः सोमस्तन्वे भवातीति भवाति शतक्रतो मादयस्व शतक्रतो इति शतक्रतो मादयस्व सुतेषु प्रास्मान् अस्मान् अववृतनासु प्रभिक्षु विक्ष्विते भिक्षु प्रत्यस्मै अस्मै पिपीषते विश्वानि विदुषे भरेति भर अरङ्गमाय जग्माये अरङ्गमायेत्यारङ्गमाय जग्मये पश्चाद्दघ्वने अपश्चाद्दघ्वने नरे अपश्चाद्दघ्वन इत्यपश्चाद् दघ्वने नर इति नरे एनं प्रत्येतः न सोमेभिः प्रत्येतनेति प्रत्येतः न सोमेभिः सोमपाताममिति सोमपातामम् अमत्रेभिर्रजेशिनम् ऋषटमिन्द्रम् इन्द्रम् सुतेभिरिन्दुभिः इन्दुभिरिन्दुभिः यदि सुतेभिरिन्दुभिः इन्दुभिः सोमेभिः इन्दुभिरिन्दुभिः सोमेभिः प्रतिभूषतेति प्रतिभूषः वेदा विश्वस्य मेधीरो धृषत्तन्तम् तन्तमिति तम् एषः ते ईशत इति ईशते अस्मा अस्मा इत्यस्मै अस्मै इदन्धसः अन्धसोऽध्वर्यो अध्वर्यो अध्वर्यो इत्यध्वर्यो प्रभार भरा सुतमिति सुतम् पवित्सहमस्य समस्य जेन्यस्य श्रद्धातोऽभिषस्तेः अभिषस्तेरवस्मरत् अभिषस्तेरित्यभिषस्तेः अवस्मरदित्यवस्मरत् यस्य यच्छम्बारम् मदे। मदे दिवो दासाय रन्धयाः दिवो दासायेति दिवाः दासाय रन्धय इति रन्धयाः। अयं सः स सोमाः सोमा इन्द्र ते सुतः पिबा पिबेति पिबा यस्य तीव्रसुतं मदम् तीव्रसुतमिति तीव्रसुतं मदं मध्यमन्तम् अन्तम् च रक्षासे इति रक्षासे। अयं स सोमा इन्द्रते सुतः पिबा यस्य गाः अन्तः अन्तरश्मानः अश्मानो मदे दृढाः अपासृजः इत्यप असृजः। अयं स सोमा इन्द्रते सुतः पिबा यस्य मन्दानो अन्धासो माघोनं दधिषे शवाः इति शवाः। अयं स सोमा इन्द्रते सुतः पिबा यो रजिवो रयन्तमः रजिव इति रजिवः रजन्तामोजः रजन्तामजते रजन्तमः यो द्युम्नैर्द्युम्नवत्तमः द्युम्नवत्तम इति द्युम्नवत्तमः सोमः सुतः सः सजन्द्र इन्द्रते तेऽस्ति अस्ति स्वधापते मदाः स्वधापत इति स्वधापते मद इति मदाः। यः शक्मस्तु विशक्मते तुविशक्मेति तुविशक्म ते राजो दामा मतीनामिति मतीनां सोमः सुतः स इन्द्रते स्वधापते मदाः। येन वृद्धो न शवासा तुरो न स्वाभिरूतिभिः ऊतिभिरित्योतिभिः सोमः सुतः स इन्द्रते स्वधापते मदाः। यमो वः ओङ्गित्योङ् वो अप्राहनं गृणीषे अप्राहनमित्यप्राहनं गृणीषे शवासस्पतिं पतिमिति पतिम् इन्द्रं विश्वासाहं नरं विश्वसहमिति विश्वासहं नरं मंहिष्ठं विश्वदर्शनिमिति विश्वदर्शनिं यं वर्धयन्तीत् यद्गिराः गिरः पतिं तुरस्य राधास इति राधासः तामित् इन्नो अस्य रोदासी देवी रोदासी इति रोदासी देवी शुष्मम् देवी इति देवी शुष्मम् सपर्यत इति सपर्यतः तद्वाह उक्थस्य बर्हणेन्द्राय उपस्तृणीषणीत्युपस्तृणीषणि विपो न यस्य यस्योतजाः ऊतयो यद्रोहन्ति सक्षित इति सक्षिताः अविदद्दक्षम् दक्षम् मित्रो नवीयान् पपानो देवेभ्यो वस्यो अचैदित्याचैत् ससवान् स्तौलाभिः ससवानिति ससवान् स्तौलाभिर्धौतरेभिः धौतरेभिरुष्या पायुरभवत् सखिभ्यः इति सखिभ्यः ऋतस्य पथि वेधाः अपायि श्रिये मनांसि देवासो अक्रन्नित्यक्रन् दधानो नाम महो वचोभिर्वपोः वचोभिरिति वपुर्दृशये वेन्यो व्या आवरित्या आवह द्युमत्तमम् दक्षम् द्युमत्तममिति द्युमत्तमम् दक्षम् देह्यस्मे अस्मे सेधा अस्मे इत्यस्मे सेधा जनानां पूर्वीररातीः अरातीरित्यरातीः वर्षीयो वयः कृणिहि शचीभिः शतेभिर्धनस्य धनस्य सातौ सातावस्मान् अस्मान् अविद्धीत्यह विद्धि इन्द्रतुभ्यं तुभ्यवित् इन्माघवन् मघवन्नभूम मघवन्निति मघवन् अभूम वयं वयं धात्रे धात्रे हरिवः हरिवो मा हरिवयति हरिवः मा विवेनः वेन इति वेनः न कीरापिः आपिर्ददृशे ददृशे मर्त्यत्र मर्त्यत्रा किम् मर्त्यत्रेति मर्त्यत्र किमङ्ग अङ्गरध्रचोदहनम् रध्रचोदहनं त्वा रध्रचोदनमिति रध्रचोदहनम् त्वाहुः आहुरित्या आहुः मा जस्वहने जस्वहने वृषभ वृषभनः नो ररीथाः ररीथा मा ते रेवतः रेवतः सख्ये सख्ये रिषाम ऋषामेति ऋषाम पूर्वेष्टे इन्द्र इन्द्रनिःशिधाः निःशिधो जनेषु निःसिध इति निःसिधाः जनेषु जहि जह्यसुष्वीन् असुष्वीन् प्र असुष्वीनित्यसुष्वीन् प्रबृह बृहा बृहणतः अबृहणत इत्यबृहणतः उदभ्राणी इव अभ्राणी इव स्तनयन् अभ्राणीपेत्यभ्राणि इव स्तनयन् नियर्ति यर्तीन्द्राः इन्द्रो राधांसि राधांस्यश्व्यानि अश्व्यानि गव्या गव्येति गव्या त्वमहसि असि प्रतिवाः प्रतिवः कारुधायाः प्रतिवयति प्रतिवाः कारुधायामा कारुधाया इति कारोधायाः मा त्वा तादामानाः अदामान आदाभन् आदाभन् दभन्मघोनाः मघोन इति मघोनाः अध्वर्यो वीर अध्वर्यो इत्यध्वर्यो वीरप्र प्रमहे महे सुतानां सुतानामिन्द्राय इन्द्राय भर भरसः स हि ह्यस्य अस्य राजा राजेति राजा यः पूर्व्याभिः पूर्व्याभिरुत उत नूतहनाभिः नूतहनाभिर्गीर्भिः गेर्भिर्वा आवृधे गेर्भिरिति गेर्भिः वावृधे गृह्णताम् ववृधयते ववृधे गृह्णताम् ऋषीणाम् ऋषीणामित्यृषीणाम् अस्य मदे मदे पुरु पुरुवर्पांसि वर्पांसि विद्वान् विद्वानिन्द्राः इन्द्रो वृत्राणि वृत्राण्यप्रति अप्रतीजाघान जघानेति जघान तमु प्र ओङ्गित्यो प्रहोषि होषि मधोमन्तम् मधोमन्तमस्मै मधोमन्तमिति मधुमन्तम् अस्मै सोमम् सोमम् वीराय वीराय शिप्रिणे शिप्रिणे विबध्यै विबध्या इति विबध्यै वाता आसुतमिन्द्रो अस्तु सोमम् हन्ता आवृत्रम् वृत्रम् वज्रेण मन्दसानः गन्ता आयज्ञम् यज्ञम् परावताः परावतश्चित् परावत इति परावताः चिदच्छा अच्छा वसोः वसुर्धीनाम् धीनामाविता अविता कारुधायाः कारुधाया इति कारोधायाः इदं त्यत् त्यत्पात्रम् पात्रमिन्द्रपानम् इन्द्रपानमिन्द्रस्य इन्द्रपानमिति इन्द्रपानम् इन्द्रस्य प्रियम् प्रियममृतम् अमृतमपायि अपायेत्यपाये मत्सद्यथा यथा सोमनसाय सौमनसाय देवम् देवं वि या अस्मत् अस्मद्वेषाः द्वेषो युजवात् युजवद्वि यंहाः अंह इत्यंहाः येनामन्दानः मन्दानो जहि जहि शूर शूरशत्रून् शत्रून् जामिमजाहमिम् अजाहमिम् मघवन् मघवन्नमित्रान् मघवन्निति मघवन् अमित्रानित्यमित्रान् अभिसेना अभिसेनानित्याभिसेनान् अभ्या आदेदीशानान् आदेदीशानान् पराचः आदेदीशानानित्यादेदीशानान् पराच इन्द्र। इन्द्र प्रमृण मृणा जहि जहि च चेति च आसुष्मा आनः स्मेति स्म नो मघवन् मघवन्निन्द्र मघवन्निति मघवन् इन्द्रपृत्सु पृत्स्वा अस्मभ्यम् पृत्स्वते मृत्सु अस्मभ्यम् महि महि वरिवः वरिवः सुगम् सुगङ्काः सुगमिति सुगम् करितिः कः अपाम् तोकस्य तनहयस्य जेषे जेष इन्द्र सूरीन् कृणिः स्म स्मानः नो अर्धमित्यर्धम् आ त्वा हराजो वृषाणो युजाना वृषारथासो वृषारश्मजः वृषारथास इति वृषारथासः वृषारश्मजोऽत्याह वृषारश्मज इति वृषारश्मजः अत्या इत्यत्याह अस्मत्राञ्चो वृषाणो वज्रवाहो वृष्णे वज्रवाह इति वज्रवाहाः वृष्णे मदा आय सुयुजो वहन्तु सुयुज इति सुयुजाः वहन्त्विति वहन्तु आरे ते वृषन् वृषाणो द्रोणः अस्थुर्घृतपृषाः घृतपृषो न घृतपृषजते घृतपृषाः नोर्मयाः ऊर्मयो मदन्तः इति मदन्तः इन्द्र प्रतुभ्यम् तुभ्यम् वृषाभिः सुराणाम् वृषाभिरिति वृषाभिः सुराणाम् वृष्णे भरन्ति वृषभाय सोममिति सोमम् वृषा असि दिवो वृषभः पृथिव्या वृषा सिन्धूनां वृषभस्तियानामिति स्तियानाम् वृष्णे त इन्दुः इन्दुर्वृषभ पीपाय स्वादु रसाः रसो मधुपेयो वराय मधुपेयजते मधुपेयाः वराजेति वराय अयं देवः सहसा जायमानः इन्द्रेण युजा पणिमस्तभायत् अयं स्वस्य पितुरायुधानि इन्दुरमुष्णात् अशीवस्य माया इति मायाः अजमः अकृणोदुषसाः उषतः सुपत्नीरयम् सुपत्नीरिति सुपत्नीः अयम् सूर्ये अदधात् ज्योतिरन्तः अन्तरित्यन्तः अयम् त्रिधातु दिवि दिवि रोचनेषु त्रितेषु विन्दतमृतम् अमृतम् निगोढमिति निगोढम् अयम् द्यावा पृथिवी विष्काभायत् अयम् रथमजनक् अजनक् सप्तरश्मिमिति सप्तरश्मिम् अयम् घोषो शच्या पक्वमन्तः अन्तः सोमाः अन्तरित्यन्तः सोमो दाधार दशायन्त्रमुत्सम् दशायन्त्रमिति दशयन्त्रम् उत्समित्युत्सम् य आनहयत् अनायत्परावताः परावतः सुनीते परावत इति परावताः सुनीते तुर्वशम् सुनीते सुनीते तुर्वशं यदुमिति यदुम् इन्द्रः सः सनाः नो युवा सखा सखेति सखा अविप्रेषित् चिद्वयाः वयो दधात अनाशुना आचित् चिदर्वहत अर्वतेत्यर्वहत इन्द्रो जेता हितं धनमिति धनम् महीरस्य अस्य प्रणीतयः पूर्वीः। प्रणीतय इति प्रणीतयः। पूर्वीरुत उत प्रशस्तयः प्रशस्तय इति प्रशस्तयः। नास्य अस्य क्षीयन्ते क्षीयन्त ऊतयाः ऊतय इत्यूतयाः। सखायो ब्रह्मवाहसे ब्रह्मवाहसेऽर्चत ब्रह्मवाहस इति ब्रह्मवाहसे अर्चत प्र च गायत गायतेति गायत। स हि हिनाः नः प्रभातिः प्रभातिर्मही प्रमातिरिति प्रमातिः महीति मही। त्वमेकस्य एकस्य वृत्रहन् वृत्रहन्नविता वृत्रहन्निति वृत्रहन् अविता त्वयोः त्वयोरसि असीत्यासि उतेदृशे ईदृशे यथा यथा वयं वयमिति वयं नयसीत् यद्वति ओङ्गित्यो अतिद्विषाः द्विषः कृणोषि कृणोश्चुक्थशंसिनाः उक्थशंसिनयत्युक्थशंसिनाः। नृभिः सुवीराः नृभिरिति सुवीराः उच्यसे सुवीरजति सुवीराः उच्यस इत्युच्यसे। ब्रह्माणं ब्रह्मवाहसं ब्रह्मवाहसं गीर्भिः ब्रह्मवाहसमिति ब्रह्मवाहसं गीर्भिः सखायं गीर्भिरिति गीर्भिः सखायमृग्मियम् ऋग्मियमित्यृग्मियम् गान् न दोहसे दोहसे हुवे हुवजति हुवे। यस्य विश्वानि विश्वानि हस्तायोः हस्तायोरूचुः ऊचुर्वसोनि वसोनिनि निर्द्विता द्वितेति द्विता। वीरस्य पृतनाशः पृतनासः इति पृतनासः। विदृढानि दृढानि चित् चिदद्रिवः अद्रिवो जनानाम् अद्रिवयत्यद्रिवः जनानां शचीपते शचीपत इति शचीपते। गृहमायाः माया अनानत अनानतेत्यानानत। तमुत्वा ओङ्गित्यो सत्य सत्यसोमपाः सोमपा इन्द्र सोमपा इति सोमपाः। इन्द्रः वाजानां वाजानां पते पत इति पते। अहो महिश्रवस्य वाह श्रवस्य वयति श्रवस्य वाह। तमुत्वा यः पुरा पुरासीथ आसीथयः यो वा नूनं नूनं हिते हिते धने धन इति धने। हव्यः सः सश्रोधि श्रुधि हवं हवमिति हवं देभिरर्वद्भिः अर्वद्भिरर्वातः अर्वद्भिरित्यर्वाद्भिः अर्वातो वाजान् वाजान् इन्द्र इन्द्रश्रवाय्यान् श्रवाय्यानिति श्रवाय्यान्। त्वया आजेष्म जेष्महितं हितं धनं धनमिति धनम् अभूरुवीर ओङ्गित्यो वीरगिर्वणः गिर्वणो महान् महान् इन्द्र इन्द्रधने धने हिते हित इति हिते। भरे वितन्तसाय्याः वितन्तसाय्य इति वितन्तसाय्याः। यात ऊतिरमित्रहन्मक्षोजहवस्तमा अमित्रहन्नित्यामित्रहन् मक्षोजहवस्तमा सहति मक्षुजावस्तमेति मक्षुजावः तमा असतेत्यसति। तया नः नो हि नुहि विनुहि रथं रथमिति रथं सरथेन रथेन रथितामः रथितामोऽस्माकेन रथितामजति रथितामः अस्माकेनाभियुग्वहना अभियुग्वनेत्याभियुग्वहना। जेषिः जिष्णो जिष्णो हितं जिष्णो इति जिष्णो हितं धनं धनमिति धनं। जये गयित्तमुष्टुहि कृष्टीनां विदर्शनिः विदर्शनिर्विदर्शनिः। पतिर्जज्ञे जज्ञे वृषक्रतुः वृषक्रतुरिति वृषक्रतुः। यो गृह्णतां गृह्णतामित् इदासीथ आसीथापिः आपिरूती ऊती शिवः शिवः सखा सखेति सखा। स त्वं त्वन्नाः अयिन्द्र इन्द्रमृळय मृळयेति मृळय। धिष्व वज्रं वज्रं गभस्त्योः गभस्त्यो रक्षोहत्याय रक्षोहत्याय वज्रिवः रक्षोहत्यायेति रक्षः हत्याय। वज्रिवजति वज्रिवः सासहीष्ठा अभि ससहीष्ठा इति ससहीष्ठाः। अभिस्पृधाः स्पृधयति स्पृधाः रत्नं रायीणां युजं सखा आयं कीरिचोदहनं कीरिचोदानमिति कीरिचोदहनं ब्रह्मावाहस्तमं हुवे ब्रह्मावाहस्तममिति ब्रह्मावाहः तमं हुव इति हुवे स हि विश्वानि पार्थिवाङ्गेकाः एको वसो निपद्यते पद्यत इति पद्यते गिर्वाणस्तमो अध्रीगुः गिर्वाणस्तम इति गिर्वाणः तमः अध्रीगुरित्यध्रीगुः सनाः नो नियुद्भिः नियद्भिराबृहण नियद्भिरते नियद्भिः आवृहण ऋणकामं कामं वाजेभिः वाजेभिरश्विभिः अश्विभिरित्यश्विभिः गोमद्भिर्गोपते गोमद्भिरिति गोमद्भिः गोपते धृषत् गोपत इति गोपते धृषतिति धृषत् तद्वाह गोगाय गाय सुते सुते सटा पुरुहूताय पुरुहूताय सत्त्वाने पुरुहूतायेते पुरुहूताय सत्त्वान इति सत्त्वाने शंयत् यद्गवे गवेन न शाकिने शाकिन इति शाकिने न घ घा वसुर्नि निजमते यमते दानं दानं वानस्य गोमातः गोमात इति गोमातः यत्सीमुप उपश्रवते श्रवद्गिराः गिर इति गिराः कुवित्सस्य कुवित्सस्य प्राहि हि व्रजं गोमन्तं दस्युहा गोमन्तमिति गोमन्तं दस्युहा कमहत् दस्युहेति दस्युहा कमदिति कमहत् शतेभिरप अपहनः नो वरत् वरदिति हि वरत् इमा पुत्वा ओङ्गित्यो त्वा शतक्रतो शतक्रतो इति शतक्रतो अभिप्र प्रणो नुवुः नो नुवुर्गिराः गिर इति गिराः इन्द्रावत्सं वत्सन्न न मातराः मातर इति मातराः धूनाशं सख्यं दुर्नशमिति दुर्नशं सख्यं तव गौः गौरासि असि वीर वीरगव्यते गव्यत जते गव्यते अश्वो अश्वायते अश्वायते भव अश्वजतजित्यश्वयते भवेति भव समन्दस्वाह्यन्धसो राधसे तन्वा आमहे नस्तोदारं निरेकारः इमा उत्त्वा सुते सूते नक्षन्ते सुते सूत इति सुते सुहुते नक्षन्ते गिर्वणः गिर्वणो गिराः गिर इति गिराः वत्सं गावाः गावो न धेनवाः धेनव इति धेनवाः पुरोतमं पुरूणां पुरोतममिति पुरोतमं पुरूणां स्तोतॄणां विवाचि विवाचीति विवाचि वाजेभिर्वाजयतां वाजयतामिति वाचयताम् अस्माकमिन्द्र इन्द्रभूतो भूतु ते स्तोमाः स्तोमो वाहिष्ठः वाहिष्ठो अन्तहमः अन्तामयत्यन्तहमः अस्मान् राजे राजे महे महे हिनो हिन्विते हिनो अधि ब्रुवुः ब्रुवः पाणीनां पणीनां परिशिष्ठे परिशिष्ठे मूर्धन्नस्थात् अस्थानित्यस्थात् उरुः कक्षाः कक्षो न गाङ्ग्यः गाङ्ग्य इति गाङ्ग्यः यस्य वायोरिव वायोरिव द्रवत् वायोरिवेति वायोः इव द्रवद्भद्रा भद्रा रातिः रातिः सहस्रिणी सहस्रिणीति सहस्रिणी सद्यो दानाय दानाय मह्मते मह्मात इति मह्मते तत्सु सुनाः नो विश्वे विश्वे अर्यः अर्य आसदा आसदा सदा गृह्णन्ति गृह्णन्ति कारवाः कारवयते कारवाः ब्रुवं सहस्रदातहवं सहस्रदातामं सूर्यं सहस्रदाताममिति सहस्रदातहवं सूर्यं सहस्रदातहवं सहस्रदाताममिति सहस्रदातहवं त्वामित् इद्धि इह वा आमहे। हवामहे साता वादस्य कारवाः कारभजते कारवाः त्वां वृत्रेष्विन्द्र इन्द्र सत्पहतिं नराः सत्पहतिमिति सत्पहतिं नरस्त्वां त्वां काष्ठासु काष्ठास्वर्वातः अर्वातयत्यर्वातः सत्त्वं त्वन्नाः नश्चित्रवज्रहस्त वज्रहस्तधृष्णुजा वज्रहस्तेति वज्रहस्त धृष्णुजा महः धृष्णुजेति धृष्णुजा महस्तावानः स्तवानो अत्रिवः अत्रिवयत्यत्रिवः गामश्वम् अश्वम् रथ्यमिन्द्र इन्द्रसं सङ्कीर किरसत्रा सत्रा वाजं न जिज्ञुष इति जिज्ञुषे यः सत्राः विचर्षणिः सत्राहेति सत्राः विचर्षणिरिन्द्रम् विचर्षणिरिति विचर्षणिः इन्द्रं तं हूमहे वजमिति वजं सहस्रमुष्कतुभिः सहस्रमुष्के च सहस्रमुष्क तुभिः न सत्पहते तुभे नृम्णे तुभे नृम्ण सत्पाते भव सत्पातचित् सत्पहते भव समत्सु नः समत्सुते समत्सु नो वृधे वृधजते वृधे बाधासे जनान् वृषभेव मन्युना वृषभेवेति वृषभा इव मन्युना घृषौ मीढे मीढर्हृचीषव ऋतीषवेतृहृचीषव अस्माकं बोध्यपिता अपिता महाधने तनोषु महाधनजते महाधने तनोष्वप्सु अप्सु सूर्ये अप्स्वित्यप्सु सूर्य इति सूर्ये इन्द्रज्येष्ठं ज्येष्ठं नः न आभार भरं ओजिष्ठं पपुरि श्रवाः इति श्रवाः ये नेमे इमे चित्र इमे इतीमे चित्रवज्रहस्त वज्रहस्तरोदासी वज्रहस्तेति वज्रहस्त रोदासी ओभे रोदासी इति रोदासी ओभे उभे सुषिप्र उभे इत्युभे सुषिप्रप्राः सुषिप्रेति सुषिप्रा प्रा इति प्राः त्वामुग्रम् उग्रमवासे अवासे चर्षणीसहं राजन् चर्षणिसहमिति चर्षणिसहं राजन् देवेषु होमहे इति होमहे विश्वासो सुनाः नो विथुरा पिब्धना वसो मित्रान् वसो इति वसो अमित्रान् सुषः आन् कृधे सुसहानिति सुसः आन् कृधेति कृधे यदिन्द्र इन्द्र नाहोषीष्वाङ् ओजाः एत्या ओजो नृम्णं च कृष्टिषु कृष्टिष्विति कृष्टिषु यद्वा वा पञ्च क्षितीनां द्युम्नमाभार आभार भरसत्रा विश्वानि पौंस्येति पौंस्या यद्वा वा तृक्षो मघवन् द्रुह्यौ मघवन्निति मघवन् द्रुह्या वाजने आजने जने यत्पूरौ कच्च च वृष्ण्यमिति वृष्ण्यम् अस्मभ्यं तद्रेहि सन्नृषाह्ये मित्रान् नृसह्य इति नृसह्ये अमित्रान् पृत्सु तुर्वणे पृत्स्विते मृत्सु तुर्वण इति तुर्वणे इन्द्र त्रिधातुः शरणम् त्रिधात्विति त्रिधातु शरणम् त्रिवरोधम् स्वस्तिमत् त्रिवरोधमिति त्रिवरोधम् स्वस्तिमदति स्वस्तिमद छर्दिर्यच्छ यच्छ मघवद्भ्यश्च मघवद्भ्य इति मघवद्भ्यः च मह्यं च यावया आदित्युं यवयेति यवया दिद्युमेभ्यः येभ्य इत्येभ्यः एकौ यता। गव्यता मनसा शत्रुमादभुः आदभुराभिप्रघ्नन्ति आदभुरित्या आदभुः अभिप्रघ्नन्ति धृष्णुजा अभिप्रघ्नन्तीत्याभिप्रघ्नन्ति धृष्णुजेति धृष्णुजा अधस्मा स्मानः मघवन्निन्द्र मघवन्निति मघवन् इन्द्रगिर्वणः गिर्वणस्तनूपाः तनूपा अन्तःमः तनूपा इति तनूपाः अन्तःमो भव भवेति भव अधस्मानो वृधे भव भवेन्द्र इन्द्र नायम् नायमहव अवायुधि युधीति युधि यदन्तरिक्षे अन्तरिक्षे पतयन्ति पर्णिनाः पर्णिनो दिद्यवाः दिद्यवस्तिग्ममोत्थानः तिग्ममोत्थान इति तिग्ममोत्थानः यत्र शूरासः शूरासस्तन्वाः तन्वो वितन्वते प्रिया वितन्वत इति वितन्वते प्रिया शर्म पितॄणामिति पितॄणाम् अधस्मा स्मा यच्छ तन्वे एतने तने च छर्दिरचित्तम् अचित्तं यावय द्वेषाः यवजेति यवय द्वेष इति द्वेषाः इन्द्र सर्गे अर्वतश्चोदया आसे महाधने महाधन इति महाधने असमने अध्वानि वृजिने पथि श्येनां इव श्रवस्यतः श्येनानिवेति श्येनान् इव श्रवस्यत इति श्रवस्यतः सिन्धोऽङ्ग्रिव प्रवने सिन्धो निवेति सिन्धोन् इव प्रवन आशुया यतः आशुजेत्य आशुया यतो यदि क्लोशमनु अनुष्वनि स्वनीति स्वनि आये ये वयाः वयो न वर्वृतत्यामीषि आमीषि गृभीताः बाह्वोर्गवि गवेति गवे स्वादुष्किल किलायम् अयम् मधुमान् उत मधुमानिति मधुमान् उतायम् अयम् तीव्रः किलायम् अयम् रसावान् उत रसावानिति रसावान् उतायम् अयमित्ययम् उतो नो उतो यत्युतो वा अस्य पपिवांसमिन्द्रम् पपिवांसमिति पपिवांसम् इन्द्रं न कः कश्चन च न सहते सहत आहवेष्वित्या आहवेषु अयम् स्वादुरिह इह मदिष्ठः आस यस्येन्द्राः इन्द्रो वृत्रहत्ये ममाद वृत्रहत्ययते वृत्रहत्ये ममादेति ममाद पुरोनियः यश्चौत्ना शम्बरस्य विनवतिं नवतिं नव च देह्याः देह्यो वोहन् हन्निति हन् अयं मे पीत उदीयर्ति यर्ति वाचमयम् अयं मनीषामुशतीम् उशते महदीकः अजीकरित्याजीकः अयं षडुर्वीः उर्वीरामिमीत अमिमीत धीराः धीरो न याभ्याः याभ्यो भुवनं कच्च न आरे अयं सः स यः यो वरिमानं पृथिव्या वर्ष्मानं दिवः दिवो अकृणोदयम् अयं सः सजिति सः अयं पीयूषं तिसृषु प्रवत्सु सोमाः प्रवत्स्विति प्रवत्सु सोमो दाधारोरु पूर्वा अन्तरिक्षमित्यन्तरिक्षम् अयं विदच्चित्रदृशे एकवर्णाः चित्रदृशे एकमिति चित्रदृशे एकम् अर्णः शुक्रसत्मनामुषसा शुक्रसत्मनामिति शुक्रसत्मनाम्। उषसामनीके अनीक इत्यनीके अयम् महान् महान् महता महता स्कम्भानेन स्कम्भानेनोद् उद्याम् यामस्तभ्नात् स्तभ्नात् वृषभः वृषभो मरुत्वान् मरुत्वानिति मरुत्वान् वृषद्भिः कलशे कलशे सोमम् सोममिन्द्र इन्द्रवृत्रः वृत्रः शूर वृत्रहेति वृत्रः शूरसमरे समरे वसूनाम् समरयति समरे वसूनामिति वसूनाम् माध्यन्दिने सवने सवान आवृषस्व आवृषस्व वृषस्व रजिस्थानाः रजिस्थानो रजिम् रजिस्थानजते रजिस्थानाः रयमस्मासु अस्मासु धेहि धेहीति धेहि इन्द्र प्रणाः नः पुरयेते वा पश्य पुरयेते वेति पुरयेता इव पश्य प्रणाः नो नय नय प्रतरम् प्रतरम् वस्याः प्रतरमिति प्रतरम् वस्यो अच्छ अच्छेत्यच्छ भवा आसुपारः सुपारो आदिपारयः सुपारयते सुपारः अतिपारयो नाः अतिपारय इत्यादिपारयः नो भव भवा सुनीतिः सुनीतिरुत सुनीतिरिति सुनीतिः उत वामनीतिः वामनीतिरिति वामनीतिः उरुन्नाः नो लोकम् लोकमनु अनु नेषि नेषि विद्वान् विद्वान् स्वर्वद् स्वर्वज्योतिः स्वर्वदिति स्वाहावद् ज्योतिरभाजम् अभाजम् स्वस्ति स्वस्तिरि स्वस्ति विश्वादे त इन्द्र इन्द्रस्थवीरस्य स्थवीरस्य बाहो बाहो उप बाहो इति बाहो उपस्थेयाम स्थेयाम शरणा शरणा बृहन्ता बृहन्तेति बृहन्ता वरिष्ठेनः न इन्द्र इन्द्रबन्धुरे बन्धुरे धाः धावहिष्ठयोः वहिष्ठयोः शतावन् शतावन्नश्वायोः शतवन्निति शतवन् अश्वायोरा एत्य इषमावक्षि आवक्षि वक्षीषा इषाम् वरिष्ठाम् वरिष्ठाम् मानाः नस्तारीत् तारीन्मघवन् मघवन् राजाः मघवन्निति मघवन् राजो अर्यः अर्य इत्यर्यः इन्द्रमृळ मृळमह्यम् मह्यम् जीवातुम् जीवातुमिच्छ इच्छ चोदय चोदय धियम् धियमयासः अयासो न धाराम् धारामिति धाराम् यत्किम् किञ्च चाहम् अहम् त्वायुः त्वायुरिदम् त्वायुरिति त्वायुः इदम् पराहमि परामि तत् तज्जुरस्व जुरस्व कृधि कृधि मा देववन्तम् देववन्तमिति देववन्तम् त्रातारमिन्द्रम् इन्द्रमपितारम् अपितारमिन्द्रम् इन्द्रम् हवे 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 सुहवम् हवे हव इति हवे हवे सुहवम् शूरम् सुहवमिति सुहवम् शूरमिन्द्रम् इन्द्रमितेन्द्रम् वयामि शक्रम् शक्रम् पुरुहूतम् पुरुहूतमिन्द्रम् पुरुहूतमिति पुरुहूतम् इन्द्रम् स्वस्ति स्वस्ति नः नो मघवा मघवा धातु मघवेति मघवा धात्विन्द्राः इन्द्र इतीन्द्राः इन्द्रसुत्रामा सुत्रामा स्ववान् सुत्रामेति सुत्रामा स्ववान् अवोभिः स्ववानिति स्ववान् अवोभिः सुमृळीकः अवोभिरित्यवाहभिः सुमृळीको भवतु सुमृळीक इति सुमृळीकः भवतु विश्ववेदाः विश्ववेदा इति विश्ववेदाः बाधतां द्वेषाः द्वेषो अभाजम् अभाजम् कृणोतु कृणोतु सुवीर्यस्य सुवीर्यस्य पताजः सुवीर्यस्येति सुवीर्यस्य पतायस्याम स्यामेति स्याम तस्या वयं सोमतो यज्ञस्यापि भद्रे सौ मनसे स्याम सुत्रामा सुत्रामा स्ववान् सुत्रामेति सुत्रामा स्ववान् इन्द्राः स्ववानिति स्ववान् इन्द्रो अस्मे अस्मे आरात् अस्मे इत्यस्मे आराच्चित् चिद्वेषाः द्वेषः सनुतः। सनतर्जुहुजोत् युजोत्रिजुजोत् अव त्वे त्वे इन्द्र त्वे इति त्वे इन्द्र प्रवताः प्रवतो न प्रवत इति प्रवताः नोर्मिः ऊर्मिर्गिराः गिरो ब्रह्माणि ब्रह्माणि नियुताः नियुतो धवन्ते नियुत इति नियुताः धवन्त इति धवन्ते पुरो न राधाः राधः सवना सवना पुरोणि पुरोण्यपः अपोगाः गावद्रिन् वज्रिन्युवसे युवसे सं समिन्दोन् इन्दोनितीन्दोन् कये ईं स्तवत् स्तवत्कः कः पृह्णात् पृणात्कः को यः जाते यजाते यद् यदुग्रम् उग्रमित् इन्मघवा मघवा विश्वः मघवेति मघवा विश्वः वेत् अवेदित्यवेत् पादा आविव प्रहरन् पादा आविवेति पादौ इव प्रहरन्नन्यमन्यम् प्रहरन्निति प्रहरन् अन्यमन्यम् कृणोति अन्यमन्यमित्यन्यम् अन्यम् कृणोति पूर्वम् पूर्वमपारम् अपारम् शतेभिः शतेभिरिति शतेभिः शृण्वे वीरः वीर उग्रमग्रम् उग्रमग्रन्तमायन् उग्रमुग्रमित्युग्रम् उग्रम् दमायन्नन्यमन्यम् दमयन्निति दमयन् अन्यमन्यमदिने नीयमानः अन्यमन्यमित्यन्यम् अन्यम् अदिने नीयमान इत्यति नीयमानः एधमानद्विलुभयस्य एधमानद्विलित्येधमानद्विट् उभयस्य राजा राजा चोष्कूयते चोष्कूयते विशाः विष इन्द्राः इन्द्रो मनुष्यान् मनुष्यानिति मनुष्यान् परा पूर्वेषां सख्या सख्या गृह्णक्ति वृणक्ति वितर्तुरानः वितर्तुराणो अपहरेभिः वितर्तुरानजिते वितर्तुराणः अपहरेभिरेति एतेत्येति अनानुभूतिरवधून्वानः अनानुभूतिरित्यनानुभूतिः अवधून्वानः पूर्वीः अवधून्वानयत्यावधून्वानः पूर्वीरिन्द्राः इन्द्रः शरदाः शरदस्तर्तरीति तर्तरीतीति तर्तरीति रूपम् रूपम् प्रतिरूपः रूपम् रूपमिति रूपम् रूपम् प्रतिरूपो बभूव प्रतिरूप इति प्रतिरूपः बभूव तत् तदस्य अस्य रूपम् रूपम् प्रातिचक्षणाय प्रतिचक्षणायेति प्रतिचक्षणाय इन्द्रो मायाभिः मायाभिः पुरुरूपाः पुरुरूपा ईयते पुरुरूपजते पुरुरूपाः ईयते युक्ताः युक्ता हि ह्यस्य अस्य हराजः हराजः शता शता दश दशेति दश इदानो हरिता हरिता रथे रथे भूरि भूरि त्वष्टा त्वष्टेह इह राजति राजते राजति को विश्वाः विश्वाः द्विषतः द्विषतः पक्षाः पक्षा आसते आसत उत उतासीनेषु आसीनेषु सूरिषु सूरिष्विति सूरिषु अगव्योति क्षेत्रम् क्षेत्रमागन्म आगन्म अगन्म देवाः देवा उर्वे उर्वे सति सति भूमिः भूमिरंहोरणा अंहोरणाभूत् अभूरित्याभूत् बृहस्पते प्रतिचिकित्सा चिकित्सा गविष्टौ गविष्टावित्था गविष्टाविदिगो इष्टौ इत्था सते सते चारित्रे चरित्र इन्द्र इन्द्रपन्थाम् पन्थामिति पन्थाम् दिवे दिवे सदृशीः दिवे देव इति दिवे दिवे सदृशीरन्यम् सदृशीरिति सदृशीः अन्यमर्धम् अर्धम् कृष्णाः कृष्णा असेधत् असेधतप अपसत्पादः सत्पानो जाः जा इति जाः अहम् दासा दासा वृषभः वृषभो वस्नयन्ता वस्नयन्तो रव्राजे वस्नयन्ते ते वस्नयन्ता उदव्राजे वर्चिनम् उदव्राजयत्युदव्राजे वर्चिनम् शम्बारम् शम्बारम् च चेति च प्रस्तोकयित् प्रस्तोकयिति प्रस्तोकः इन्नो राधासः। राधारस्ते त इन्द्र दश कोशायीः दश वाजिनाः वाजिनो ओदात् अदादित्यादात् दिवो ओदासादतिथिग्वस्य दिवो ओदासादिवाह दासात् अतिथिग्वस्य राधाः अतिथिग्वस्येत्यातिथिग्वस्य राधः शाम्बरम् वसु प्रत्यग्रभीष्म अग्रभीष्मेत्यग्रभीष्म दशाश्वान् अश्वान् दश कोशान् कोशान् दश वस्त्राधिभोजन अधिभोजनेत्यधिभोजन दशो हिरण्यपिण्डान् दशो इति दशो हिरण्यपिण्डान् दिवो दासात् हिरण्यपिण्डानिति हिरण्यपिण्डान् दिवो दासादसानिशम् दिवो दासादिति दिवाः दासात् असानिशमित्यसानिशम् दश रथान् रथान् प्रष्टिमतः शतम् प्रष्टिमत इति प्रष्टिमतः शतम् गाः गा अथर्वभ्य इत्यथर्वाभ्यः अश्वथः पायवे दात् अदादित्यादात् महिराधाः राधो विश्वजन्यम् दधानान् विश्वजन्यमिति विश्वजन्यम् दधानान् भरद्वाजान् सार्ञ्जयः भरद्वाजानिति भरद्वाजान् सार्ञ्जयो अभ्याजष्ट अजष्टेत्याजष्ट वनस्पते वीट्वङ्गः वीट्वङ्गो हि वीट्वङ्गयते वीडो अङ्गः हि भूया अस्मत्सखा प्रतरानः अस्मत्सखेत्यस्मत्सखा प्रतरानः सुवीराः प्रतरान इति प्रतरानः सुवीरजते सुवीराः त्वभिः सन्नद्धो असि सन्नद्ध इति सन्नद्धः असि वीरयस्वास्थाता आस्थाता ते आस्थातेत्य आस्थाता ते जयतु जेत्वा जेत्वानीति जेत्वानि दिवस्पृथिव्याः परि पर्योजाः ओज उद्भृतम् वनस्पतिभ्यः उद्भृतमित्युद्भृतम् वनस्पतिभ्यः परि वनस्पतिभ्य इति वनस्पतिभ्यः पर्याभृतम् आभृतम् सहाः आभृतमित्याभृतम् सह इति सहाः अपामोच्मानम् ओच्मानम् परिगोभिः गोभिरावृतम् आवृतमिन्द्रस्य आवृतमित्यावृतम् इन्द्रस्य वज्रम् हविषा रथम् यजेति यज इन्द्रस्य वज्रो मरुतामनेकम् अनेकम् मित्रस्य गर्भो वरुणस्य नाभिरिति नाभिः सेमाम् इमान्नाः नो हव्यदादिम् जुषाणः हव्यदादिमिति हव्यदादिम् जुषाणो देव रथ प्रति हव्या गृभायेति गृभाय उपश्वासय श्वासय पृथिवीमुत उत द्याम् पुरुत्रा ते पुरुत्रेति पुरुत्रा ते मनुताम् विष्ठीतम् जगत् विस्थितमिति स्थितम् जगदिति जगत् सतन्तुभे सजोः सजोरिन्द्रेण सजोरिति सजोः इन्द्रेण देवैर्दूरात् दवीयो अपासेध सेध शत्रूनिति शत्रून् आक्रन्दय बलमोजाः ओजो नः न आधाः धाणिः निष्टाणिः स्तनिः दुरिता बाधामानः दुरितेति दुहिता बाधामान इति बाधामानः अपप्रोथ दुन्दुभे दुच्छुना इतः इत इन्द्रस्य मुष्टिरहसि असि वीरयस्वेति वीरयस्व अमो राजा अज प्रत्यावर्तयेमाः प्रत्यावर्तयेति प्रति आवर्तय। इमाः केतुमत् केतुमत्तुन्तुभिः केतुमदिति केतुमत् तुन्तुभिर्वापदीति वापदीतीति वापदीति समश्वापर्णाः अश्वापर्णाश्चरन्ति अश्वापर्णा इत्यश्वपर्णाः चरन्ति नः नो नराः नरोऽस्माकम् अस्माकमिन्द्र इन्द्ररथिनाः रथिनो जयन्तु जयन्ति ते जयन्तु। हरिः ओम्। इति चतुर्थाष्टके सप्तमोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திகதர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய ஜெயசங்கரா.